श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 37 सर्गः। एवमुक्तस्तु सुग्रीवः लक्ष्मणेन महात्मना हनुमन्तं स्थितं पार्श्वे वचनं चेदमब्रवीत्। महेन्द्रहिमवद्विन्ध्यकैलासशिखरेषु च मन्दरे पाण्डुशिखरे पञ्चशैलेषु ये स्थिताः तरुणादित्यवर्णेषु भ्राजमानेषु नित्यशः पर्वतेषु समुद्रान्ते पश्चिमायां तु ये दिशि आदित्यभवने चैव गिरौ सन्ध्याभ्रसन्निभे पद्माचलवनं भीमाः संश्रिता हरिपुङ्गवाः अञ्जनाम्बुदसङ्काशाः कुञ्जरेन्द्रमहौजसः अञ्जने पर्वते चैव ये वसन्ति प्लवङ्गमाः महाशैलगुहावासाः वानराः कनकप्रभाः मेरुपार्श्वगताश्चैव ये च धूम्रगिरिं श्रिताः तरुणादित्यवर्णाश्च पर्वते ये महारुणे पिबन्तो मधुमैरेयम् भीमवेगाः प्लवङ्गमाः वनेषु च सुरम्येषु सुगन्धिषु महत्सु च तापसाश्रमरम्येषु वनान्तेषु समन्ततः तान् त्वमानय क्षिप्रम् पृथिव्यां सर्ववानरान् सामदानादिभिः कल्पैः वानरैः वेगवत्तरैः प्रेषिताः प्रथमं ये च मया ज्ञाता महाजवाः त्वरणार्थं तु भूयस्त्वं सम्प्रेषय हरीश्वरान् ये प्रसक्ताश्च कामेषु दीर्घसूत्राश्च वानराः इहानयस्व तान् शीघ्रं सर्वानेव कपीश्वरान् अहोभिर्दशभिर्ये च नागच्छन्ति ममाज्ञया हन्तव्यास्ते दुरात्मानः राजशासनदूषकाः शतान्यथ सहस्राणि कोट्यश्च मम शासनात् प्रयान्तु कपिसिंहानां निदेशे मम ये स्थिताः मेघपर्वतसङ्काशाः छादयन्तैवाम्बरम् घोररूपाः कपिश्रेष्ठाः यान्तु मच्छासनादितः ते गतिज्ञा गतिं गत्वा पृथिव्यां सर्ववानराः आनयन्तु हरीन् सर्वान् त्वरिताः शासनान् मम तस्य वानरराजस्य श्रुत्वा वायुसुतो वचः दिक्षु सर्वासु विक्रान्तान् प्रेषयामास वानरान् ते पदं विष्णुविक्रान्तं पतत्रिज्योतिरध्वगाः प्रयाताः प्रहिता राज्ञा हरयस्तु क्षणेन वै ते समुद्रेषु गिरिषु वनेषु च सरस्सु च वानरान् सर्वान्
रामहेतोरचोदयन् मृत्युकालोपमस्याग्नां राजराजस्य वानराः सुग्रीवस्याययुः श्रुत्वा सुग्रीवभयशङ्किताः ततस्तेऽञ्जनसङ्काशाः गिरेस्तस्मान्महाबलाः तिस्रः कोट्यः प्लवङ्गानां निर्ययुर्यत्र राघवः अस्तं गच्छति यत्रार्कः तस्मिन् गिरिवरे रताः सन्तप्तहेमवर्णाभाः तस्मात् कोट्योदशच्युताः कैलासशिखरेभ्यश्च सिंहकेसरवर्चसां ततः कोटिसहस्राणि वानराणां समागमन् फलमूलेन जीवन्तः हिमवन्तमुपाश्रिताः तेषां कोटिसहस्राणां सहस्रं समवर्तत अंगारकसमानानां भीमानां भीमकर्मणां विन्ध्याद्वानरकोटीनां सहस्राण्यपतन् द्रुतम् क्षीरोदवेलाविलयाः तमालवनवासिनः नारिकेळाशनाश्चैव तेषां संख्या न विद्यते वनेभ्यो गह्वरेभ्यश्च सरिद्भ्यश्च महाबला आगच्छद्वानरी सेना पिबन्तीव दिवाकरम् ये तु त्वरयितुं याताः वानराः सर्ववानरान् ते वीर हिमवच्छैले ददृशुस्तं महाद्रुमम् तस्मिन् गिरिवरे पुण्ये यज्ञो माहेश्वरः पुरा सर्वदेवमनस्तोषः बभूव सुमनोरमः अन्ननिष्यन्दजातानि मूलानि च फलानि च अमृतस्वादुकल्पानि ददृशुस्तत्र वानराः तदन्नसम्भवं दिव्यं फलमूलं मनोहरं यः कश्चित् सकृदश्नाति मासं भवति तत्पितः तानि मूलानि दिव्यानि फलानि च फलाशनाः औषधानि च दिव्यानि जगृहुः हरिपुङ्गवाः तस्माच्च यज्ञायतनात् पुष्पाणि सुरभीणि च आनिन्युर्वानरा गत्वा सुग्रीवप्रियकारणात् ते तु सर्वे हरिवराः पृथिव्यां सर्ववानरान् संचोदयित्वा त्वरितं यूथानां जग्मुरग्रतः ते तु तेन मुहूर्तेन कपयः शीघ्रचारिणः किष्किन्धां त्वरया प्राप्ताः सुग्रीवो यत्र वानरः ते गृहीत्वौषधीः सर्वाः फलमूलं च वानराः तं प्रतिग्राहयामासुः वचनं चेदमब्रुवन् सर्वे परिसृताः शैलाः सरितश्च वनानि च पृथिव्यां वानराः सर्वे
शासनादुपयान्ति ते। एवं श्रुत्वा ततो हृष्टः सुग्रीवः प्लवगाधिपः प्रतिजग्राह च प्रीतः तेषां सर्वमुपायनम्। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 37 सर्गः।